श्री श्रीमद्भगवद्गीते नान्गाम् अध्यायं ज्ञानकर्मसंन्यासयोगं श्रीभगवानुवाचा इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मन विभ्राह मनुरिक्ष्वाघेब्रवीत् एवं परम्परा प्राप्तमिमं राजर् शयोवितुः सकाले नेहमहता योगो नष्टः परन्तप स एवं मया तीत्य योगः प्रोक्त पुरादनः भक्तोऽसि मे सकाशेति रगस्यं चेतदुत्तमम् अर्जुनो वाचा अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतत् विजानीयां त्वमादौ प्रोक्तवान् इति श्रीभगवान् उवाच बहूनि मे व्यतीतानि जन्मानि तव सार्जुन तान्यकं वेद सर्वाणि न त्वं वेत परन्तभ अजोऽपि सन् नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवां यात्ममायया यदा यदा धर्मस्य सेर्भव भारत अभ्य अभ्युत्थनम तदात्मानं तदात्म परित्राणाय साधूनां विनाशाय साधूना विनाशा दुष्कृता धर्म युगे युगे जन्मकर्म चमे यो वेति योगे तत्व त्यक्वादेग पुनर्जन्म नईतिमाति सोर्जुन ीररागभयक्रोधामण्मया मामुपाश्रिताः बहवो ज्ञानतपसा भूतामद्भावमागताः ये यता मां प्रपद्यन्ते तां तथैव भजाम्यगं मम वर्मानुवर्धन्ते मनुष्यात् पार्थसर्वजा काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोगे सिद्धिर्भवति कर्मजा चातुर्वण्यं मया सृष्टं गुणकर्मविभाकचः तस्य कर्तारमपि मां विद्यकर्तारमव्ययं न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां यो विजानाति कर्मभिर्न सपद्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरभिमुक्षुभिः गुरुकर्मैव तस्मात्त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत् कर्म प्रवक्ष्यामि यज्ञात्वा मोच्यसेषु बात् कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः बोद्धव्यं गहना कर्मणो गतिः कर्मण्य कर्म यत् पच्येतकर्मणि च कर्म यः सबुद्धिमान् मनुषीसु सयुक्तकृत्स्नकर्मकृते यस्य सर्वे समारम्भा कामसङ्कल्पवर्जिताः ज्ञानात्मितप्तकर्माणं तमाहुपण्डितं बुधाः त्यक्त्वा कर्मफलासङ्कं नित्यदृप्तो निराश्रयः कर्मण्य प्रवृतोऽपि नैव किञ्चित् करोति स ग निराचीर्यतसिद्धात्माद्यसर्वपरिग्रहः शारीरं केवलं कर्म गुर्वन्नाप्नोति किल्बिषं यत्रुच्छालापसन्तुष्टो द्वन्द्वातीतो विमत्सरः समक्सिद्धावसिद्धौ च कृत्वा पिननिपत्यति कतसङ्कस्य मुक्तस्य ज्ञानावस्थितसीतसः यज्ञाया सरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म हवे ब्रह्मात्मनो ब्रह्मनाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना दैव दैवमेवापरे यज्ञं यो हि पर्युपासते ब्रह्माज्ञा वपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनेन्द्रियाण्यन्ये सम्याग्निषु जुह्वति सब्धादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति सर्वानीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते तर्त्रव्ययज्ञास्तवो यज्ञा योगयज्ञास्तथापरे स्वात्याय ज्ञानयज्ञा च यदयत्संसितौ रदाग अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाग अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेप्येति यज्ञभिधो यज्ञक्षपितकल्मषाग यज्ञशिष्टामृदभुजो याति ब्रह्मसनातनं नायं लोगोऽस्य यज्ञस्य कुतो न्यकुरुसत्तम एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् वित्थितान् सर्वाण्येवं ज्ञात्वा विमोक्ष्यसि श्रेयं द्रव्यमयात् यज्ञा ज्ञानयज्ञः परन्तप सर्वं कर्म किलं पात ज्ञाने परिसमाप्यते प्रनिपादेन परिप्रश्नेन सेवया उपतिष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहमेवं यास्यसि पाण्डव येन भूतान् यशेक्षेन त्रयक्षयस्यात्मन्यतो मयि अपि सेद्धसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजितं संतरिष्यसि यथेदांसि समित्तोमे भस्मसात् गुरुतोर्जुन गुरुतेर्जुन ज्ञानात्मिक सर्वकर्माणि भस्मसात् गुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं स्वयं योगसंसिद्धकालेनात्मनि विन्दति श्रद्धावान् लपते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणातिगच्छति गच्छति अज्ञच्छा संशयात्मा विनश्यति नायं लोकोऽस्ति न ना परो न सुखं संशयात्मनः योगसंन्यस्तकर्माणं ज्ञानसञ्चिन्नसंशयम् आत्मवन्तम् आत्मवन्तं न कर्माणि निबध्वनन्तिय तस्मात् अज्ञानसम्भूतं कृत्स्तं ज्ञानासिदात्मनः चित्वैनं संशयं भारत। इति श्रीमद्भगवद्गीतासु उपनिषत् सुब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसंन्यासयोगो नमो नाम चतुर्थोऽध्यायः